ओम नमो भगवते वासुदेवाय। कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनः उरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुभवनपुरे हन्तभाग्यं जनानां नम्राणां सन्निधत्ते सततमविपुरैसैरनभ्यर्थितानभिः अर्थान् कामानजस्रं विदरसि परमानन्दसान्द्रां गतिं च इत्थं निशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रं तं शक्रवाडी द्रुममभिलषति व्यर्थम् अर्थिव्रजोऽयं सूर्यस्पर्धि किरीटमूर्धतिलगत् प्रोद्भासि फालान्तरं कारुण्याकुलनेत्रमाद्रकसिदोलासं सुनासापुडं गण्डोदन्मकराभकुण्डलयुगं कण्डोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यकारपडल श्रीवत्सदि ब्रह्मजे केयूराङ्गदकङ्गणोत्तममहारत्नाङ्गुलीयाङ्गीद श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्गारि पङ्गेरुकाम् काञ्चित् काञ्चन काञ्चिलाञ्चितलसत्पीताम्बरालम्बिनीम् आलम्बे विमलाम्बुजद्युतिपदा मूर्तिं तवार्तिच्छिदम् पठन्तो नामानि प्रमदपरसिन्धौ निबदिताः स्मरन्तो रूपं ते भरत कथयन्तो गुणकथाः चरन्तो ये भक्ता त्वयि खलु रमन्ते परममुन् अहं धन्यान् मन्ये समधिगत सर्वाभिलषितान् विधूय क्लेशान् मे कुरु चरणयुग्मं धृतरसं भवक्षेत्रप्राप्तौ करमभिजते पूजनविधौ भवन्मूर्त्यालोके नयन मदते पाद तुलसी परिक्राणे क्राणं श्रवणमभिदे चारुचरिते श्रीहरे नमः श्रीहरे नमः गोपिका जीवन स्मरणं गोविन्द गोविन्द दशकं 72 अक्रूरण्डे गोकुलयात्रा कंसोदनारदगिरा व्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदयः सखि गान्धिनेयम् आहूय कार्मुकमगच्छलदो भवन्तम् आनेदुमेनम् अहिनो दहिनादशायिन् अक्रूर एष भवदङ्कृपरश्चिराय त्वदर्शनाक्षममनाक्षिदिक्पालभीत्यां तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमधिभूरितरं बभार सोऽयं हृदेन सुकृते भवदो निवासं गच्छन् मनोरथगणां त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पदिनद किञ्चिदभिव्याजनादात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदभिधाम परिज्वजेयं किं वक्ष्यते सकलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूय क्रमादभिविशन् भवदङ्कृपूदं वृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दद भवद्विविकृतिस्थलानि पुंसुष्वेष्टद भवच्चरणाङ्गितेषु किं ब्रूमके बहुजना हि तदापि जाताः एवं तु भक्तितलदा विरला परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृत कर्णरसायनानि पश्यन् प्रमोदसरिदेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयाधीत् तावद्दर्शन पशुदोहविलोकलोलं भक्तौ तमागतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्दमन्दः ब्रह्मानुभूतिरससिस्तुन्दिमोवध्वमन्दम् सायन्दनाप्लव विशेष विविक्तगात्रौ दौपीदनीलरुचिरं परलोभनीयौ नादिप्रभञ्जधृतभूषणचारुवेशौ मन्दस्मिताद्रवददौ सयुवां ददर्श दूराद्रदा समवरूह्य नन्द नमन्दमेनम् उत्थाप्य भक्तकुलमौलिमदोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य शबलोदगृहं निनेध नन्देन सागम् दादरमर्चयित्वा तं यादवं तदुदिदां निशमय्य वार्तां गोपेषु भूपतिनिदेशकदां निवेद्य नानाकदाभिरिगतेन निशामनैषीकीं चन्द्रागृहे किमुद चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बद इति प्रमदादिभूरुच्चैः आशङ्गितो निशिमरुत्पुरनादपायाका श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते। थैंक यू।